असुराय नमः महां ब्रह्मणे नमः महां विष्णुवे नमः महां रुद्राय नमः ओम महां ईश्वराय नमः महां सदाशिवाय नमः देव्याः मेरो पुष्पवृक्षे कुतवचितः कुर्मो देवता वृन्दासनाय नमः विद्यासनधाय भूमे त्वया धृता लोकास्त्वमेव विष्णाधृता पंचधारय मानित्यं भवितं गुरुजासनं अर्भाजनासेना दर्भाधाने मनः भावार्थं मखः प्राणानाय प्रणवस्य ब्रह्मार्थे देवी गायत्री छन्दः प्राणायामेन योगः ओम भूः भुवः भुवः महाराज्ञनः तपः सत्यप्रसादं तदस्तमनिकरं जयदम वज्रसं ब्रह्मभोस्वरं मम अमन तीसरा अये अरे दिव्याः मेरो पुष्पवृक्षे सुरमितः सुपरजनः कुर्मो देवता मुदासनाय नमः व्यासनधाय भूमे त्वया धृता लोकाः स्वमेव विष्णाधृता त्वञ्जधारय मानित्यं पवित्रं गुरुजासनं दर्भाजनासेना दर्भाधारय मनः प्राणमुखः प्राणानाय प्रणवस्य ब्रह्मार्थे देवी गायत्री छन्दः प्राणायामेव योगः ओम भूः भुवः स्वः ओम सत्यं तत्सुधरणीं प्रगतस्तमनिकरं जयदम उमापज्योतिरसमृतं ब्रह्मभूर्भुवस्वरं श्री परमेश्वर प्रीत्यर्थं शुभे शुभमुहूर्ते श्री महासंभवराज्ञया प्रवर्तमानस्य ब्रह्मणाधिराध्ये श्वेतवराहकल्पे वैवस्वतमोदरे कलियुगे प्रथम पादे जम्बोद्वीपे भक्तवर्षे भक्तखण्डेस्य श्रीशैलस्य ईशान्यकोणे दण्डकारण्ये गंगा उभय गोदावर्योः मध्यप्रदेशे आन्ध्रप्रदेशे श्री पार्वती राजेश्वर स्वामियोः क्षेत्रेऽस्मिन्नोर्तमनयोः किदानवनेन श्री विश्वावसुनाम संवत्सरे दक्षिणायने शरदृतौ आश्वयुजमासे शुक्लपक्षे दशम्यां तिथौ विजयदशमी पर्वदिने बृहस्पतिवासरे शुभनक्षत्रे शुभयोगे शुभकर्मण्यां विशिष्टायां श्रीमान् परमसुभसहोदरोद्भवस्य श्री श्री देवता पूजां करिष्ये अदादौ श्री महागणाधिपति पूजां करिष्ये समी देवता पूजां करिष्ये तदादौ श्री महागणाधिपति पूजां करिष्ये ओम अस्य श्री यजमानस्य गोत्रोद्भवस्य वनस्पत्रयाशे प्रवरान्ते सुगोत्रः शैशुगुरुशर्मादियोः मम सहकुटुम्बस्य क्षेमस्थैर्यधैर्यविजयाभयायुः मनावाञ्छाफलसिद्ध्यर्थं सहकुटुम्बानां क्षेमस्थैर्यधैर्यविजयाभयायुः आरोग्यैश्वर्याभिवृद्धिर्यर्थं मम समस्त शत्रुदोषनिवारणसिद्ध्यर्थं यथासिद्धि सभी देवता पूजां करिष्ये तदादौ श्री महागणाधिपति पूजां करिष्ये ओम कलशस्य मुखे ब्रह्मकण्ठे विष्णुसमावृतः मूले तत्र स्थितो ब्रह्ममुखे मातृगणात्मताः कुक्षोत्तसागरः सर्वे सप्तद्वीपावसुन्धरः अग्ने वेदसामवेदोहितरुणः अंगे सहितः सर्वे कृशामसमाधृताः आत्मवायुं सर्वं स्वाभूतान्यापः प्राणावापः वसुवापनमोपमृतमपः सम्रायापः विडालापः स्वरालापः सन्दागक्ष्यापः ज्योतिर्क्ष्यापः प्रजोगक्ष्यापः सत्यमातः सर्वादेवः भोः सुदे नमो देवते भागे जलस्मिन् सन्निधिरो आयान्तु श्री श्री देवता पूजार्थं सत्यशेखरकाः कृशोदकेन पूजाद्रव्यार्थं प्रोक्ष्य देवम् आत्मानं च सम्प्रोक्ष्य देवम् आत्मानं च सम्प्रोक्ष्य ओम श्री महागणाधिपतये नमः ओम असरे देवनमस्मासुतजहम्मप्राणमहनोदे सूर्यं तमनमदेवयानसो अमृतमयि प्राणामृतमापः प्राणानेव यथास्थानमुपफयते मुख्यमित्ते असुर प्राणप्रतिष्ठापनं महोत्सव सुभृंग महान्तरनृढतो मुख्यमित्ते असुर प्राणप्रतिष्ठापनं महोत्सव महोत्सव सभी महागणाधिपतये नमः ध्यायामि आवाहयामि नवरत्नस्थापित सिंहासनं समर्पयामि पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनं समर्पयामि शिरसि समर्पयामि ब्रह्माभवस्वामि भगवतानि भोज्य प्रदानं भयना यजसे याव सर्वमनसहस्य भाये देनः वसुदेव भद्रः तस्मान्यनमः सच्चयाजनः आपोजनेधायनः श्री महागणाधिपतये नमः शुद्धाभिस्नानं समर्पयामि ओम याथर्घ्या फलाभुपायास पुण्येः बृहस्पति प्रसव आस्थानं जन्म ब्रह्मसः श्री महागणाधिपतये नमः नारिकेल फलोदक स्नानं
ओम भद्रकर्णे सुनयाम देवाः ब्रह्मस्य महाक्षरजत्राः सरणे सुष्वासुस्रोहे येसेम देवहि यदायुः स्वस्य इन्द्रो तस्रवा सुस्रं पोषा विश्ववेदाः स्वस्य नस्ताक्षो कृष्णवेहि स्वस्य नो बृहस्पतिर् दधातु ओम तत्सान्तिहि श्री महागणाधिपतये नमः नारिकेलफलादिकस्नानं समर्पयामि नारिकेलफलादिकस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि श्री महागणाधिपतये नमः नारिकेलफलादिकस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि वस्त्रं अभ्यस्रासुस्राज्ञाधिपतेन हसुराः पूयमानः अभिचन्द्राभृतवे नमः ज्ञाभ्यः स्वागतं देव सौमा श्री महागणाधिपतये नमः माधं द्रौपदाय पूजयामि ओम प्रसाद आयुष्यमग्रियं प्रतिमज्ज सुखं यज्ञापवेदं नमः सुवेदः श्री महागणाधिपतये नमः यज्ञापवेदार्थं पुष्पान् समर्पयामि गन्धद्वारां नराधर्षां नित्यपुष्टां करेशनीं ईश्वरेयं सर्वभूतानां दामिहापुष्पये श्रीं श्री महागणाधिपतये नमः अलङ्करणार्थं दिव्यश्रीचन्दनं समर्पयामि ओं गं सुमुखाय नमः ओं गं एकदन्ताय नमः ओं गं कपिलाय नमः ओं गं गजकर्णकाय नमः ओं गं लम्बोदराय नमः ओं गं विकटाय नमः ओं गं विघ्नराजाय नमः ओं गं विनायकाय नमः ओं गं धूमकेतवे नमः ओं गं गणाध्यक्षाय नमः ओं गं फालचन्द्राय नमः ओं गं गजाननाय नमः ओं गं वक्रतुण्डाय नमः ओं गं सर्वकर्णाय नमः ओं गं हेरम्बाय नमः ओं गं स्कन्दपूर्वजाय नमः ओं गं सर्वसिद्धिप्रदाय नमः श्री कुमारगुरवे नमः श्री महागणाधिपतये नमः षोडशनामभिः पूजां समर्पयामि आग्रहे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां श्री महागणाधिपतये नमः धूपमाघ्रापयामि दीपं सात्विं प्रवृत्तसंयुक्तमहिना योजितं नियं गृहानमङ्गलं दीपं त्रयाज्य दमनाभः भक्त्या दीपं प्रयच्छामि देवाय परमात्मने द्राहिमानर्काद्भवनमोस्तुते दीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनं समर्पयामि नमस्करोमि नैवेद्यं ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यत्वक्तेन पूजयामि अमृतमस्तमृतमसि श्री महागणाधिपतये नमः नारिकेल सहित ब्रह्महार सहित कदलीफल सहित श्वेतशर्करान् निवेदयामि ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि शुद्धाचमनं समर्पयामि श्री महागणाधिपतये नमः ताम्बूलं भुगीबलस्य कर्पूरेणागवल्लीदलैर्जितं मुक्ताचूर्णेन संयुक्तं ताम्बूलं प्रतिगृह्यतां श्री महागणाधिपतये नमः मुखवासनार्थं ताम्बूलं समर्पयामि घोरेभ्य इति नीराजनम् गणेश महाराज की जय। सुमुखस्यैकदन्तस्य गजकर्णकः लम्बादरस्य विघ्नराजाविनायकः धूमकेतुर्गणाध्यक्षपादचन्द्रागजाननः वक्रतुण्डस्वरूपकर्णो हेरम्बस्कन्धपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे नग्यमे तथा संग्रामे सर्वकार्येषु विघ्नः तस्य न जायते श्री महागणाधिपतये नमः सुवर्णदिव्यमन्त्रपुष्पान् समर्पयामि श्री महागणाधिपतये नमः सुवर्णदिव्यमन्त्रपुष्पान् समर्पयामि छत्रमार्च्छादयामि चामरेण विद्यामि विद्यन्दर्शयामि एतत्सर्वयामि आन्दोलकानरोहयामि नक्ष्मानरोहयामि वेदानरोहयामि मूषिकानरोहयामि संसराजापचार भक्त्यापचार शिक्ष्यापचार पूजयामि भगवान् सर्वात्मकः एतत्परं श्री महागणाधिपतिदेवता सुप्रीता सुप्रसन्ना वरदा श्री महागणाधिपति प्रसादं सरसा गृह्णामि।
श्री महागणाधिपति प्रसादं सरसा गृह्णामि सहस्रवर्णा देवी शतमूला शतांगा सर्वब्रह्मणे पापं प्रणासने श्री महागणाधिपति प्रसादं सरसा गृह्णामि अमृत प्रसाद सिद्धि और विद्यमयंत देवाः धर्मान प्रथमान यहनागम महिमान सुजते यद्पूर्वे साध्यात् संत देवाः श्री महागणाधिपति क्षेमाय पुनरागमनाय च రివర్స్ కొడుతున్నాయి మీరైతే రివర్స్ కొడుతున్నాయి మాకు మీదుగా వేయండి వద్దు నేను చొట్ట కుదిరెట్టాలి చొట్ట కుదిరెట్టాలి దాంట్లో ఉంటుంది చక్కగా అలంకరించారు రాజేశ్వర స్వామి వారిని పార్వతీదేవి అందరూ చూసి ధరించండి. రామా అవి చూడు శివుడు బాగున్నా पद्मनाभ दामोदर संकृष्ण वासुदेव प्रद्युम्न वृद्ध पुरुषोत्तम लौक्षज नारसिंहाच्युत जनार्दन उपेन्द्र हरे श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमो नमः उत्तिष्ठत भूतसागाः ते भूमार्गाः ते शामारोधेन ब्रह्मकर्म समारभे ओम भूः भुवः ओम स्वः महान्यनः नमः ओम सत्यमोदत्सर्वैनि मगदर्शनहरिहरं प्रियदेवं पद्यदर समृद्धं ब्रह्मकोर भवस्वरं हमारे गुणमम उपादवन्ते क्षेत्वाला श्री ब्रह्मेश्वरमतिस्या श्री ब्रह्मेश्वरपरिजद्धं सुभेश्वरमि महत्ते श्री महासंभारज्ञया प्राप्तमन सिद्धि ब्रह्म प्रार्थे श्वेतपराः कल्पे वसुतमनोदरे कलियुगे प्रथमपादजं भोजने भरतवर्षे भरतकन्या सुश्रीशैलस्य ईशान्यकोणे गंगा जलदेशे आंध्रदेशे श्री पार्वतीराजेश्वर स्वामियोः क्षेत्रेऽस्मिन् वर्तमानयोः गिदाव्यमानेन श्री विश्वावसनाम संवत्सरे दक्षिणायने सर्वकृतौ आश्वयुजमासे शुक्लपक्षे दशम्यान्तधौ गुरुवासरे नक्षत्रे सुयोगे शुभकर्णयां गुरुविशेषविशिष्टायां समुदतौ अस्य भगवतो देवदेवस्य गणदाने दिव्यावतारस्य मध्यान्तरहितस्य श्री देवताय नमः हर्द्रकुंकुम पूजां करिष्ये अथातो श्री महागणाधिपति पूजां समर्पयामि श्री स्मितावताय नमः ध्यायामि आवाहयामि नमस्कृतावत सिंहासनं समर्पयामि पादयोः आद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनं समर्पयामि समर्पयामि ओम आत्महिष्टामि नमस्कारमुद्यदधातन हेरणाचेषे यावस्सुतमनसः तस्य भार्यः सुदैव भद्रः आर्गमावाहये सख्यादिनः आपोजनेधाजनः श्री स्मितावताय नमः रामकृष्ण हाजमनं समर्पयामि नमस्करोमि स्नानानन्तरं सुधाजमनं समर्पयामि नमस्करोमि वस्त्रम् अभ्यवस्त्रासौ सुनान्यरुषाभेन हुसुदिगाः भूयमानः अभिचन्द्रापट्टवेन ओहरिण्याभ्यः स्वागतदेव सोम श्री श्रीगर्भादिदेवताय नमो नमः वस्त्रयुग्मं समर्पयामि यज्ञापवेदं ब्रह्मं पवित्रं प्रजापतेर्य सहजं प्रस्तात् आयुष्यमग्रे अमृतमञ्च शुभ्रं यज्ञापवेदं मलमस्ततेजः
श्री सिमे देवताय नमो नमः यज्ञोपवेदार्थं पुष्पान् समर्पयामि सिमे दुर्गा देवताय नमो नमः यज्ञोपवेदार्थं पुष्पान् समर्पयामि गन्धद्वारान्तराधर्षान् च पुष्टान् करिष्यणीम् ईश्वरेकं सर्वभूतानां तामिह पुष्पये श्री सिमे गर्भादि देवताय नमः द्वितीय श्री चन्द्रं समर्पयामि प्रकृत्यै भद्राणि नीताः प्रणताः स्मताम् अपराजिता देव्यै नमो नमः रुद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दूरूपायै सुखायै ततुतं नमः ओं कल्याणाय प्रणतां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यां भूभृतां लक्ष्म्यै सर्वाण्यैत्यै नमो नमः दुर्गायै दुर्गपालायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अथ सौम्यात रौद्राये सतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठाये देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कृष्णरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इंद्रियाणामधीष्ठात्री भूतानां भाग्यरेषिया भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः चितिरूपेण या कृत्स्नामेतद्व्याप्यस्थिता जगत्तु नमस्तस्यै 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 नमो नमः स्वतासुरैः पूर्वमभीष्टसंश्रया तथासुरेन्द्रेण दिनेषु सेविता करोतु सानः शुभहेतुरीश्वरी शुभानि प्रधान्यभिहन्तु तापतः यासां प्रथम चोदत्तोदत्तप्ये अस्माभिरीसुरे नमस्यते या च स्मृत्या तत्क्षणमे हद्रः सर्वपदे सर्वापदे भक्ति विनम्रपूर्वमूर्तिभिः नमस्ते शरण्ये शिवे सानुकंपे नमस्ते जगद्व्यापिके विश्वरूपे नमस्ते जगद्वंदोपादार नमस्ते शरण्ये शिवे सानुकंपे नमस्ते जगद्व्यापिके विश्वरूपे नमस्ते जगद्वंदोपादार नमस्ते जगत्तारयत्राय दुर्गे नमस्ते जगद्विद्यमान स्वरूपे नमस्ते महायोग विज्ञान रूपे नमस्ते नमस्ते सदानंद रूपे नमस्ते जगत्तारयत्राय दुर्गे अनाथस्य देवस्य तस्मात्स्याभ्यां तस्य वेदस्य पदस्य जतो ममैकाग्रतन्देवसारगते नमस्ते जगत्तारयत्राय दुर्गे अरण्येरणे सूत्रमध्ये नले सागरे प्रान्तरे राधिके ममैकाग्रतन्देवसारणहोगा नमस्ते जगत्तारयत्राय दुर्गे पारे महापुस्तरे चन्द्रघोरे सागरे मध्यतामेह भाजात् नमस्सन्दिके चन्द्रदोत्तन्नलीलास् समखण्डिता खण्डिता शेषसत्रो ममैकाग्रतन्देवसारबीजम् नमस्ते जगत्तारयत्राय दुर्गे
ममे वाघमावा धृता सत्यवादी विजाता क्रोधना क्रोधनिष्ठा इडा पिंगला कुम शिशुम्ना च नाणे नमस्ते जगत्तारे विद्राह दुर्गे नमो देवदुर्गे शिवे भीमनादे सरस्वत्यनन्दत्य मौघस्वरूपे भूतसुते कारणगाते सुते त्वं नमस्ते जगत्तारे विद्राह दुर्गे शरणमसिसुराणां सुतर्घ्याधाराणां मुनिमनिजपशवरां दुष्टमित्रास्तुधानां इदं स्तोत्रं या प्राप्तमः भूतारहेतुं संजमेक संजं वापरणात् भवसङ्कटात् विच्यतेनाथ संयो भूस्वर्गेर्वा सुरसातले ब्रह्मं वासोकमेकं वायुः पठेत् भक्षमांसिरा सर्वं दुष्टं प्राप्नोति ब्रह्मं प्रणनामस्य देवेशि किं सद्यतबोधते सवराजगतं देवी संक्षेपाद्गतं मया श्री सिद्धेश्वरेन्द्रे ब्रह्मश्लोक श्री दुर्गास्तोत्रं संपूर्णम् श्री अपराजितादेव्यै नमः हरिद्रकुङ्कुमपूजैः पूजयामि हरिद्रकुङ्कुमानि पूजयामि श्री दुर्गादेव्यै नमः अवरोद्धारक दुर्गास्तोत्रपारायणं समर्पयामि धूपमाघ्रापयामि वनस्पतिर्भवेद्दिगे नानाखण्डैर्सुगन्धः खे सर्वदेवानां धूपोऽयं प्रतिगृहीतान् श्री दुर्गादेव्यै नमः श्री अपराजितादेव्यै नमः धूपमाघ्रापयामि दीपं साकिन्द्रवन्त संयुक्त महिला योजितं गृहात्मकं देवराज दिव्राभः प्रत्यादेपं छात्रवाय परमात्मने राहिमान्नरकाध्वरा दिव्यज्योतिर्नमोस्तुते दीपं दर्शयन् धूपदीपानन्दं सुधाजनं समर्पयामि नमस्करोमि धूपदीपानन्दं सुधाजनं समर्पयामि नमस्करोमि नैवेद्यं सनकसोपान्निवेदयामि ओम ఆయన చాలా అక్కడ వైశ్రవణో దదాతు కుబేరాయ వైశ్రవణాయ మహారాజాయ నమః. ओम राजाधिराजाय प्रसन्नसाधिने नमो विष्णुसाय प्रसन्नमेकामाय कामेश्वर वै श्रवणोददातु कुबेराय वै श्रवणाय महाराजाय नमः तद्ब्रह्माय तदात्मा ओम तत्सत्यं ओम तत्सर्वं ओम तत्परो नमः तस्सर्वभूतेषु भायाय स्वमर्तषु वन्यज्ञस्त्वं वृषचारस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिर्वतदाभाभोज्योतिरसमृतब्रह्मपूर्वसोः ईशान सर्वज्ञानं ईश्वर सर्वभूतानां ब्रह्मा शिवोऽस्मि सदा शिवं ज्ञातवेदसे सर्वापसौममादि यतवरदः कुबेरः सनं परिषदुत्कारस्व नारे विशुद्धं धृता जगहेताम् अग्निवर्धां दर्शात्वं देवैराजने कर्मफलेषु जुष्टां
दुर्गां देवीगं शरणमहं प्रपद्ये सुतरसुतरसे नमः ज्ञे त्वं पारयामयोऽस्मान् स्वस्ति दुर्गान् स्वाहा पूषभुधे बहलान भवे भवादोकायतनयाय संयोः विश्वानिनो दुर्गः जातवेदसिन्धन्नभावादर्तादवर्षे नेत्रवर्मणसागृणानो अस्माकं बोध्यर्तादनूनां प्रतनाजतकं सहमानमुग्रमुग्रमुग्रवेम परमात् सदस्तादं सनः परशुतुदुर्गान् विश्वाक्षामदेवो तुदुर्दाद्यग्नेः प्रत्नाशकमेधिहो ध्वरेषु सनात्रमतानभ्यस्य सत्से स्वाञ्जाज्ञेतरवप्रयस्वा स्मभ्यञ्च सौभगमाय स्वागो भर्जुष्टमयि हर्षिकुन्दरेन्द्र विष्णोर्जरेम नागस्य पुष्टमपसंवसानः वैष्णवे लोके हिमालयन्तान् आध्यायनाय विद्महे कन्याकुमार धीमहि तन्नो दुर्गः प्रचोदयात् महादेव्यै च विद्महे पुत्रपत्नी च धीमहि तन्नो गौरी प्रचोदयात् समी समयते पापं समी शत्रुरासं अर्जुनस्य धर्मधारी रामस्य वीरक्षणे మళ్ళీ 3 సార్లు श्री श्री देवताय नमः श्री श्री देवताय नमः सुवर्णस्य मधुपुष्पान् समर्पयामि चतुर्दामर सर्वोपचार भक्त्योपचार सिद्ध्योपचार पूजयामि भगवान् सर्वात्मकः చెప్పండి అందరూ కూడా అపరాధ సహస్రాణి క్రియంతే అహర్నిశం మయా దాసోయం ఇది మామత్వ క్షమస్వ పరమేశ్వరి క్షమ్యతాం పరమేశ్వరి శ్రీ అపరాజితీ దేవి నమః క్షమార్పణ పూర్వక నమస్కారం సమర్పయామి అచ్చా ఒకసారి చదువుతా దాంట్లో చదువుతా రాత్రి వచ్చి తిరుగుతారు దేవుడు నేను చెప్పి మాటలు చెప్తూ తిరిగేయచ్చు మీరు చెప్పేస్తానండి 3 సార్లు శమయతే పాపం శమీ శత్రు వినాశిని అర్జునస్య ధనుర్ధారి రామస్య ప్రియదర్శిని శమయతే పాపం శమీ శత్రు వినాశిని అర్జునస్య ధనుర్ధారి రామస్య ప్రియదర్శిని శమయతే పాపం శమీ శత్రు వినాశిని అర్జునస్య ధనుర్ధారి రామస్య ప్రియదర్శిని మీ పేరు పాత్రం చెప్పండి మామూలుగా శమయతే పాపం శమీ శత్రు వినాశనం అర్జునస్య ధనుర్ధారి రామస్య ప్రియదర్శిని శమయతే పాపం శమీ శత్రు వినాశనం అర్జునస్య ధనుర్ధారి రామస్య ప్రియదర్శిని శమయతే పాపం శమీ శత్రు వినాశనం అర్జునస్య ధనుర్ధారి రామస్య ప్రియదర్శిని అయిపోయి 3 అయిపోయిన వాళ్ళు
శమయతే శమయతే పాపం పాపం శమి శమి శత్రు శత్రు వినాశని వినాశని అర్జునస్య అర్జునస్య ధనుర్ధారి ధనుర్ధారి రామస్య రామస్య ప్రియదర్శని ప్రియదర్శిని శమి శమి శమయతే శమయతే పాపం పాపం శమి శమి శత్రు శత్రు వినాశనం వినాశనం అర్జునస్య అర్జునస్య ధనుర్ధారి ధనుర్ధారి రామస్య రామస్య ప్రియదర్శని ప్రియదర్శిని శ్రీ అపరాజిత పరాజిత దేవ్యై నమః దేవ్యై నమః. నేను కూడా తిరిగేస్తున్నాను. శమయతే పాపం శని శత్రువినాశని అర్జునస్య ధనుర్ధారి రామస్య ప్రియదర్శిని. అదేదో ఇచ్చేసి నువ్వు ఇచ్చేచ్చు కదా శమి శమయతే పాపం శమీ శత్రు వినాశిని అర్జునస్య ధనుర్ధారి రామస్య ప్రియదర్శిని. ఈ విధంగా 3 సార్లు చెప్పి ప్రదక్షిణం చేస్తూ చివరిన పేరు బాత్రూమ్ రాసి ఆ కాగితాన్ని ఆ జమ్మి వృక్షానికి ఉంచుతారు. రైట్. ఇంకా ఊరేగింపు. ఎక్కడి నుంచి తీసి అక్కడ పెట్టాము. ఆ విధంగా అందరూ ప్రదక్షిణ చేసి వారి యొక్క కాగితాలని చెట్టుకి పెడతారు. ప్రసాద వితరణ జరుగుతుంది. తర్వాత ఊరేగింపు ఉంటుంది.